देव्य उवाच एवमेतत् बली शुम्भोऽनुशुम्भाच्छातिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा सत्वं गच्छ मयोक्तं ते यदेतत् सर्वमाधृतः तदा चक्ष्वा सुरेन्द्राय स च युक्तं करोतु यत् इति श्रीमार्कण्डेयपुराणे सावर्णिके मन्वन्तरे देवी महात्म्येया देव्या दूतसंवादो नाम पञ्चमोऽध्यायः समाप्तम्। आहुति क्लीं जयन्ती साङ्गायै सायुधायै सशक्तिकायै सपरिवारायै सवाहनायै धूम्राक्षै विष्णुमायादि चतुर्विंशत् देवताभ्यो महा आहुतिं समर्पयामि। नमः स्वाहा।